परमात्मने नमः। अथ अष्टमोऽध्यायः। अर्जुनोवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तमधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं नियोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवो करो विसर्गकर्मसंस्थितः अधिभूतं खरो भाव पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अंधकारे च मामेव स्मरन् उक्त्वा कलेवरं यः प्रायाति समद्भावं याति नास्ति तत्र संशयः यं यं वापि स्मरन् भावं त्यजन्त्यन्ते कलेवरं तं तमेव इति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मृत्य च मय्यर्पितमनो बुद्धिर्मामेवैष संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितार मनोरणीयां समनुस्मरेद्यः सर्वस्य धातार्मचिन्त्य रूप आदित्यवर्णन्तमसप्रस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव प्रोर्मध्ये प्राणमावेश सम्यक् सतं परं पुरुषमुपैति दिव्यं यदक्षरं वेदविदो विदन्ति विशन्ति यद्यतो यो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं जनति तत्ते पदं सङ्ग्रहेण प्रवक्षे सर्वद्वाराणि संयम्य मनोहृदि निरुद्ध च मूर्ध्याधायात्मनः प्राण मास्थितो योगधारणाम् ओमित्येकाग्रं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति अन्देहं स याति परमाङ्गतिम् अनन्यचेता सदं यो मां स्मरति नित्यशः तस्यां श्लोपार्थ नित्योक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमाङ्गताः आब्रह्मभुवनाल्लोका पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्ते महर्यद्ब्रह्मणो विदुः रात्रियुगसहस्रान्तां ते होरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्ति हरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामस्यैवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशपार्थ प्रभवन्ति हरागमे परस्तस्मात् भावोऽन्यो व्यक्ताव्यक्तसनातनः यस्सर्वे भूतेषु नश्यत्सु न विनश्यति अव्यक्तखरो इत्युक्तस्तमाहुः परमाङ्गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्य परपार्थ भक्त्या लभ्यस्तुनन्या यस्यान्तस्थानि भूतानि येन सर्वमिदं यत्र काले त्वनावृत्तिः आवृत्तिं चैव योगिनः प्रयाता यान्ति तङ्कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरशुक्ल षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तदा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसञ्ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतीह्येते जगतशाश्वते मते एकया यात्यनावृत्तिः मन्या वर्तते पुनः नैते श्रुति पार्थजानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रतिष्ठितम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। हरे नमः हरे नमः हरे नमः।